उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहम्। शङ्करस्य च कर्ता स्याम् उपहन्यामि माः प्रजाः। उत्सीदेयुः इमे लोकाः न कुर्यां कर्म चेत् अहम्। शङ्करस्य च कर्ता स्याम् उपहन्याम् इमाः प्रजाः। उत्सीदेयुरिमे लोका। उत्सीदेयुरिमे लोका। न कुर्यां कर्म चेदहम्। न कुर्यां कर्म चेदहम्। शङ्करस्य च कर्ता स्याम्। शङ्करस्य च कर्ता स्याम्। उपहन्यामि माः प्रजाः। उपहन्यामि माः प्रजाः। उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहम्। उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहम्। शङ्करस्य च कर्ता स्यामुपहन्यामि माः प्रजाः। शङ्करस्य च कर्ता स्यामुपहन्यामि माः प्रजाः। उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहम्। शङ्करस्य च कर्ता स्यामुपहन्यामि माः प्रजाः। उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहम्। शङ्करस्य च कर्ता स्यामुपहन्यामि।